श्रीगणेशाय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहम जानि गर्भधमा त्वम जासि गर्भधम्मा गायत्रे त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहत्तुष्णिहा ककुप्सोचेभिः शम्यन्तु त्वा द्विपदा चतुष्पदास्त्रिपदा षट्पदाः विछन्दा सछन्दाः सूचेभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वाले वीरे रथ्यो नरश्मिन्न जज्जाग्रतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदधे कुधीराः जलपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजो गुंखि यस्मिन् प्रतिष्ठिता रथनाभाभिवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुख्याने नीयते भेषुभिर्वाजिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतः स्पृत्वात्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं जलभूतं च भाव्यम् उतामृतत्वशेषानो जदन्येनातिरोहति एतावानस्य महिमातो ज्यायांश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयपुरुषः पादोश्चेहा भवत् पुनः ततो विख्वं विक्रामशासनानशने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्दिव्या सर्वभूतः संभृतं त्रिकदाज्यं पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च ये तस्माद्दिव्या सर्वभूतरिचः सामानि जज्ञिरे छन्दागुंषि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जज्ञिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः क्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे जल्पुरुषं व्यदधुः कविधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहो किमूरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यः पद्भ्याङ्कुशूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्रान् वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेषणोर्द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रान् तथा लोकान् अकल्पयन् यद्पुरुषेण हविका देवा जज्ञमतन्वत वसन्तो स्यासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जज्ञन्तन्वानान् अबध्नन् पुरुषं पशुम् जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः
सन्ति देवाः अद्भ्यः संहृतः पृथिव्यै रसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टाभिदधद्रूपमेति तन्मतस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुकं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्तैवं ब्राह्मणो विद्या तस्य देवा असन्वशे श्रीश्चते लक्ष्मीश पत्न्यावहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यात्तम् इष्णन्निखाणा मुम्म इखाण सर्वलोकम् हरिः ॐ आशुः शिशानो बृहभो न भीमो घना घनः क्षोभणस्य रेखणीनाम् सङ्क्रन्दनो निमिष एकवीरः शतगुंसेना अजयत्साकमिन्द्रः सङ्क्रन्दनेना निमिषेण जिष्णुना जुत्कारेण दुश्चवनेन दृष्णुना तदिन्द्रेण जयत तसहध्वं युधो नरैकुवस्तेन वृष्णा सैकुवस्तैः सनिखङ्गिरिवशी सगुंसिष्टा सयुध इन्द्रो गणेन सगुंसिष्टजित् सोमपा बाहु सजुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रा अपबाधमानः प्रभञ्जसेनाः प्रमिळो युधा जयन्नस्माकमेध्यविता रथानाम् बलविद्यायस्तविरः प्रवीरः सहस्मान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रविदं वज्रबाहुञ्जयन्तमज्मप्रमृणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुंसखायो अनुसगुंरवध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः सतमन्युरिन्द्रः दुश्यवनः प्रदनाखाड्डयुध्योष्माकगुंसेना अवतु प्रयुसु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंसर्दौग्रह्म महामनसां भुवनच्यवानां गोको देवानां जयतामुदस्तात् उद्धरेखयमघवन्नायुधानुसत्त्वनां मामकानां मनाकुशे उद्वृत्रहन्वाजिनां युद्रथानां जयतां जन्तु गोखाः अस्माकमिन्द्रः समृते कुध्वजे स्वस्माकं जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्माओ देवा अवता हवेखो अमेखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गानपे परेः अभिप्रेहि निर्दह हर्षशोकैरन्धेनामित्रा तमसा सचन्ताम् अवसृष्टा परापतशरभ्ये ब्रह्म सगुंसिते गच्छामित्रान् प्रपद्यशमामीखां कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः शर्म जचतु उग्रावः सन्तु बाहवो नादृश्या जथा सथ असौजासेना मरुतः परेषामभेदिन ओजसा स्पर्धमाना ताङ्गूहत तमसा पव्रतेन जथामि अन्यो अन्यन्न जानन्न जत्रवाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जचतो विश्वाः शर्म जचतु मर्माणि ते वर्मणा च दयामि सोमस्त्वा राजामृतेनानुवस्ताम् पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तो हरिः ॐ बिभ्राट् बृहपिबतु सौम्यं मध्वायुर्दधज्ञपदावविहृतम् वातजोतो जो अभिरक्षतित्मना प्रजाः पुपोख पुरुधा विराजति उदुतञ्जात वेद सन्देवं वहन्ति केतवः दिशे विश्वाय सूर्यम् जेनापावकतक्षा पुरण्यन्तञ्जना अनु
त्वं वरुण पश्यसि नैव्यावद्वर्जो आगतगुं रथेन सूर्यत्वचा मध्वा जज्ञगुं समञ्जाते तं प्रज्ञता यं वेन चित्रं देवानां तं प्रज्ञता पूर्वथा विश्वते मथा ज्येष्ठतातिं परिखदगु सर्विदं प्रतीचीनं व्रजनन्दोहसे धुनिमा शुञ्जयन्तमनुयाशु वर्धसे अयं वेनश्चोदयत् कृष्णिगर्भा ज्योतिर्जरायुरजसो विमाने इममपागुसङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्तुकश्च आन इडाभिर्विदते सुषस्ति विश्वानरः सविता देव एतु अपि जथा जुवानो मत्सथानो विश्वं जगदभिपित्वे मनीख जदद्रगच्च वृत्रहन्नुदगा अभिसूर्य सर्वं तदिन्द्रदेवशे तरणि विश्वदर्शतो ज्योतिषृदसि सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तुर्विततगुं सञ्जवार जदेदयुक्तहरितः सदस्ताद्रात्रिवासस्तनुतैसिमस्मै तन्मित्रस्य वरुणस्याभिचचे सूर्यो रूपं कृणुते ज्योरुपस्थे अनन्तमन्यदृशदशपाजः कृष्णमन्यभिहरितः संवरन्ति वडमहा असि सूर्यवडादित्यमहा असि महस्ते सतो महिमा पनशते तादेव महा असि वट्सूर्यस्रवसा महा असि सत्रा देव महा असि मनहा देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यसनिरगुंहसः पिबृता निरवद्यात अन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् हरिः ॐ नमस्ते रुद्रमन्यव उतोतैकवे नमः बाहुव्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा शन्तमया गिरिशन्ता विचाकशेः जामिकुङ्गिरशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरुमा हि गुंसेः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्चा बदामसि जथा नः सर्वमि जगदयक्ष्मगुं सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्यो भिकक अहिंस्य सर्वाञ्जं भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जय जय न गुंरुद्राभितो दिक्षु श्रिताः सहस्रशो वैखा गुंहेड ईमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीनुखे अथौजे अस्य सत्वानो हन्देभ्यो करन्नमः प्रमुञ्च धन्वनस्तुमुभयोराज्ञोर्जाम जास्यते हसैखवः पराता भगवो भव विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जायिकव आभुरस्य निकङ्गदिः जाते हेतिर्विदृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् विनक्तु विश्वतः अथौ जयकुधिस्तवारे अस्मन्निदेहितम् अवतत्य धनुष्टगुं सहस्राक्षशते कुदे निशीर्यसल्याना मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो वर्भकं मानो क्षन्तमुतमानो क्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिकः मानसोकेतनये मान आयुखिमानो गोकुमानो अश्वे कुलीरिकः मानो वीरानिद्रभामिनो बधीर्विक्वन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सपिञ्जराय त्विकीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुषाय व्याधिने नानां पतये नमो
नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्राय तदायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिणस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो चैर्घोकाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभाय स्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणैकुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिगागुसद्भ्यो मुषिणतां पतये नमो नमो शिवद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नमः उष्णीकिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इकुमद्भ्यो धन्वायिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयश्चद्भ्यो षड्भ्यश्च नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जागद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमो नमः आव्याधिनीभ्यो विविजन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो ग्रसेभ्यो ग्रसपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकालेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च वृत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीदुष्टमाय च कुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्हीयसे च नमो वृद्ध्याय च सवृद्धे च नमो ग्र्याय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्र्याय च शिभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगलभ्याय च नमो जगन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमो वृपर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिशर्वाय च नमः आशुहेणाय च आशुरथाय च नमः शूराय च भेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेकुधिमते च नमस्तीक्ष्णे सवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो बीघ्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो बर्ह्याय च बर्ह्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमोग्राय च भीमाय च नमोग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शस्व्याय च फेन्याय च नमः सिकत्याय च प्रभाजाय च नमः किगुंशिलाय च क्षयाय च नमः कपर्दिने च पुलस्तये च नमः एडिण्याय च प्रपथ्याय च नमो प्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेक्याय च नमः काट्याय च गौवरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पागुसभ्याय
लोप्याय च रस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः इकुकृद्यो धनुकृद्यश्चवो नमो नमो वः किरीकेभ्यो देवानामुहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनिर्हतेभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहित आसां प्रजानां मेषां पशूनां भेर्मा रोगमोचनः किञ्चनामरुद्राय तपसे कपदिने क्षयद्वीराय प्रभरामहे मतिः जथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनोः शिवा विश्वाहा भेखजी शिवा ऋतस्य भेखजी तया नो मृडजीवसे परिनो रुद्रस्य हेतिर्वृणतु परितेखस्य दुर्मतिरघायोः अवस्थिरा मघवधस्तनुखमीडवस्तोकायतनयाय मृड मे दुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिम्बसान आचर पिनाकं बिभ्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो नमस्मिन्निवपन्तु ताः सहस्राणि सहस्रो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि जे रुद्रा अधिभूम्यां तेखागु सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेखागु सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठा दिवगुं रुद्रा उपसृताः तेखागु सहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः तेखागु सहस्रयोजने वदन्वानि तन्मसि जे वृक्षे कुशस्विञ्जरा नीलग्रीवा विलोहिताः तेखागु सहस्रयोजने वदन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः तेखागु सहस्रयोजने वदन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृता आयुजुधः तेखागु सहस्रयोजने वदन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रिकाहस्तानि खङ्गिणः तेखागु सहस्रयोजने वदन्वानि तन्मसि जेन्ने खूपि विदधति पात्रे खूपिबतो जनान्न तेखागु सहस्रयोजने वदन्वानि तन्मसि जयेतावन्तश्च भूयागुंससदिशो रुद्रा विकस्तिरे तेखागु सहस्रयोजने वदन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जेदि विजेखाम्बरिकमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्विग्मो जस्तिनो द्वेष्टितमेखाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जेखाम्बात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते जन्विग्मो जस्तिनो द्वेष्टितमेखाञ्जं मे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नलिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते चन्दिक्मो जस्तिनो द्वेष्टितमेखाञ्जं मे दद्मः हरिः ओं माभयगुं सोमभृते तव मनस्तनूखु बिभृतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्राम्लिकया तञ्जुखस्व स्वाहैखते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमहजवदेवम्यकम् जथानो वस्य संस्कृत्यथानः श्रेयसंस्कृत्यथानो व्यवसाय यात वेखजमसि वेखजङ्गवेश्वाय पुरुखाय वेखजम् सुखं मेखाय मेष्ये त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रा वसन्तेन परो मूर्जवतोतिः अवतत धन्वा पिनाकावसः कृतिवासा अहिगुंसन्नः शिवोतिः त्र्यायुखञ्जमदग्नेः कस्य पश्यत्र्यायुखम् जद्देवे पुत्र्यायुखं तन्नो अस्तु त्र्यायुखम् शिवो नामासिस्वधिस्ते पिता नमस्ते अस्तु मामाहि पुंसेः निवर्तयाम्यायुखे नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धूलिश्च सा संवाचाभियुवाच विक्षिपः स्वाहा अग्निगुं हृदये नाशनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जग्ना सर्वमतस्नाभ्या
स्थापयामीशानमन्युना महादेवमन्तः परिशब्देनो ग्रन्देवं वनिष्ठुना वसिष्ठहनुः सिंहेनिकोश्याभ्याम् उग्रं लोहितेन मित्रगुंसोर्वृत्रेण रुद्रं दोर्वृत्येनेन्द्रं प्रक्रीडेन मरुतो ललेन साध्यान् प्रमुदा वस्य कण्ठ्यगुं रुद्रस्यान्तः पार्श्व्य महादेवस्य चक्षुर्वस्य वनिष्ठुः पशुपतेः पुरी तथा लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुसेभ्यः स्वाहा मागुसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मृजभ्यः स्वाहा मृजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निष्कृते स्वाहा प्रायश्चित्ते स्वाहा भेकजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृतवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः गुं स्वाहा हरिः ॐ वाजश्च मे प्रसवश्च मे प्रियतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जगेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जगेन कल्पन्ताम् ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परोभूमि च मे शरीराणि च मे आयुश्च मे जरा च मे जगेन कल्पन्ताम् ज्येष्ठञ्च मे आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च वरिकिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जगेन कल्पन्ताम् सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिक्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे जगेन कल्पन्ताम् ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखा च मे सुदिनञ्च मे जगेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मे जगेन कल्पन्ताम् शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वसीयश्च मे यशश्च मे जगेन कल्पन्ताम् ऊर्ज मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे सद्धिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मे औद्यञ्च मे जगेन कल्पन्ताम् रहिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे छितञ्च मे नञ्च मे चुच मे जगेन कल्पन्ताम् वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपत्यञ्च मे रिद्धञ्च मे रिद्धिश्च मे कृतञ्च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे जगेन कल्पन्ताम् प्रियश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे डवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जगेन कल्पन्ताम् अश्माश्च मे मृत्तिकाश्च मे गिर्यश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे सीसञ्च मे त्रिपुच मे जगेन कल्पन्ताम् अग्निश्च मे आपश्च मे वीरुधश्च मे औषधयश्च मे कृष्णपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जगेन कल्पन्ताम् वसुश्च मे वसतिश्च मे कर्म च मे शक्तिश्च मे यथश्च मे हेमश्च मे इतिहास मे गतिश्च मे जगेन कल्पन्ताम् अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूखा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे जगेन कल्पन्ताम् मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे दाता च मे इन्द्रश्च मे तुष्टा च मे इन्द्रश्च मे वरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जगेन कल्पन्ताम् पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे समा च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे जगेन कल्पन्ताम् अग्मुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च मे उपागुंश्च मे अजामश्च मे ऐन्द्रवायवश्च मे मैत्रा वरुणश्च मे आश्विनश्च मे प्रतिव्रस्थानश्च मे शुक्रश्च मे मन्ती च मे जगेन कल्पन्ताम् आग्रहिणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे
मे वैश्वानरश्च मे हिरण्यश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाग्निवतश्च मे हारियोजनश्च मे जग्रेन कल्पन्ताम् श्रुतश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकमणे च मे पूतभृच्च माधवनीयश्च मे वेदश्च मे वरिश्च मे बभृतश्च मे स्वगाकारश्च मे जग्रेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे कुलयः सकलयोदिश्च मे यज्ञेन कल्पन्ताम् व्रतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वशी मे बृहद्रतन्तरे च मे यज्ञेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रियस्त्रिंशश्च मे यज्ञेन कल्पन्ताम् चतुस्रश्च मे षोश्च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे एकत्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे यज्ञेन कल्पन्ताम् त्रयविश्च मे द्वितीयवार्च मे द्वितीयोहि च मे पञ्चाविश्च मे त्रिवत्सश्च मे त्रिवत्साश्च मे तृतीयवार्च मे तृतीयोहि च मे यज्ञेन कल्पन्ताम् अष्टवार्च मे अष्टोहि च मुख्याच मे वशाच मे ऋभवश्च मे वेहश्च मे नड्वाश्च मे धेनुश्च मे यज्ञेन कल्पन्ताम् वाजाय स्वाहा ससवाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहा हेमुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिनाय स्वाहान्त्याय भवनाय स्वाहा भुवनश्यपतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा इयन्तेराणित्राय जन्तासि च मनभूर्जे त्वा विष्टे त्वां प्रजानां त्वाधिपत्याय आयुर्जग्रेन कल्पन्तां प्राणो जग्रेन कल्पन्तां चक्षुर्जग्रेन कल्पन्तां श्रोत्रं जग्रेन कल्पन्तां वाक्जग्रेन कल्पन्तां मनोजग्रेन कल्पन्तां आत्मा जग्रेन कल्पन्तां ब्रह्मा जग्रेन कल्पन्तां ज्योतिर्जग्रेन कल्पन्तां पुष्पजग्रेन कल्पन्तां पृष्ठं जग्रेन कल्पन्तां जग्यो जग्रेन कल्पन्तां स्तोमश्च जजुश्च ऋक्षसाम च बृहच्च रसन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वेट् स्वाहा हरिः ॐ ऋचं वाचं प्रपदे मनोजजुः प्रपदे साम प्राणं प्रपदे चक्षुः श्रोत्रं प्रपदे वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्पतिः भूर्भुवः स्वः कया नश्चित्र आभुवदूति सदा वृतः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानामगुमिष्टो मसदन्धसः दृढाचिता हृदेवसो अभिगुणः सखीनामविता चरित्रिणाम सतं भवास्योतिभिः कया त्वन्न ऊत्या विवृन्दसे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजते शन्नो अस्तु द्विपदे शञ्चतुष्पदे शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः भवता गुंसन्नस्तपतु सूर्यः शन्नः कनिकतदेवः पर्जन्यो अभिवरेखतु आहानिशं भवन्तु नः शगुं रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रा वरुणा रातहव्या शन्न इन्द्रा पूषणा वाजसातौ शमिन्द्रा सोमा सुविताय संजोः शन्नो देवीरविषय आपो भवन्तु पीतये संजोरविस्रवन्तु नः शोना पृथिविनो भवानक्षरा निवेशनी यचानः सर्वसप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातनः महेरणाय चक्षसे यो वः शिवतमो रसस्य वाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवोजसयाय जिन्वत आपो जनयथाचनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोकदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते त्रिगुहा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते त्रिगुहा जोक्ते सन्दृशजीव्या संयोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे सोजिखे नमस्ते
अस्वर्तिके अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनेत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओखदयः सन्तु दुर्मित्रिया तस्मै सन्तु जोस्मान् द्वेष्टियन्वरमिन्द्युमः तच्चक्षुरेव हितं पुरस्तात् शुक्रं चरता पश्येम सरदः शतं जीवेम सरदः शतकुं शृणुयाम सरदः शतं प्रब्रवाम सरदः शतमदीनाः श्याम सरदः शतं भूयश्च सरदः शतात्तरिः ॐ स्वस्ति न इन्द्रो वृधश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखधेषु पयो दिव्यन्तरिक्षे पयोधाः पयस्वतेः प्रदिशः सन्तु मह्यम् ॐ विष्णोरराटमसि विष्णोः स्नप्तेस्तो विष्णोः स्यूरसि विष्णो ध्रुवोऽसि वैष्णवसि विष्णवे त्वा ॐ अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवश्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ शिवो नाम स्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसेः निवर्तयाम्यायुखे नाद्याय प्रजननाय राय स्वोखाय सुप्रजास्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि परासुव जज्भद्रं तन्न आसुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोगधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वे कामा एकवेदानां गुणरसो यस्साम सर्वे कामे वैवेन मेतद् वेदानां गुणरसेना विकिञ्चते ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु।